पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरं हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्षणनुकुर्याम विश्वं शान्तिसमन्वितं शान्ति शान्ति शान्ति। अद्य अस्माकं कारकवर्गस्य 12तमः वर्गः 11 वर्गाः समाप्ताः। वयम् इदानीं विभक्तीनां परिचये वयं स्मः। तत्र द्वितीया विभक्तिः गतसप्ताहे आरब्धा। तत्र द्वितीया विभक्तेः विषये किञ्चित् ईषत् मात्रं पुनः स्मरणं कुर्मः। द्वितीया विभक्तिः त्रिधा प्रयुज्यते। कारक द्वितीया, गतदिवसस्य वर्गस्य टिप्पणी पुस्तिकां पश्यति अवगन्तुं शक्यते। कारक द्वितीया, उपपद द्वितीया, कर्म प्रवचनीय द्वितीया इति द्वितीया विभक्तिः त्रिधा प्रयुज्यते। कर्म प्रवचनीय द्वितीया इति काचित् कश्चन विशेषविधिः सामान्यतः उपपद द्वितीया विभक्तौ अन्तर्भवति। अत्र कारक द्वितीया इति विषयः आरब्धः अस्माभिः गतसप्ताहे। तत्र कर्तुरीप्सिततमं कर्म इति तत्र कारक विभक्ति विधायकानि सूत्राणि 8 सूत्राणि सन्ति। तत्र तत् मया प्रतिपादितमस्ति, गतसप्ताहे मया उक्तमस्ति। तर्हि तत्र प्रथमं सूत्रमस्ति कर्तुरीप्सिततमं कर्म, कर्तुः आप्तुम् इष्टतमं कारकं कर्मसप्ञं स्यात्। एतस्य विवरणं कृतं। तत्र पाचकः तण्डुलान् पचति इत्यादि वयम् उदाहरणानि अपि दृष्टवन्तः। तद् कर्तुरीप्सिततमं कर्म इति एकः विषयः। द्वितीयः विषयः अपि अस्माभिः चर्चितं। यदा उदाहरणं ग्रामं गच्छन् तृणं स्पृशति इति उदाहरणं। तत्र ग्रामगमनम् ईप्सिततमम् अस्ति। तर्हि कश्चन ग्रामं गच्छति, गमनकाले तृणं स्पृशति। यदा मार्गे तृणानि भवन्ति, तृणस्य स्पर्शः अपि भवति कदाचित्। परन्तु गृहतः सः तृणस्पर्शार्थं न निर्गतः, सः ग्रामं गन्तुं निर्गतः। मध्ये तृणस्पर्शः जातः, परन्तु तत्र तृणमपि कर्म अस्ति, परन्तु ईप्सिततमं नास्ति। तर्हि तत्र वदति तथा युक्तं च अनीप्सितम् इति नियमः। ईप्सिततमवत् क्रियया युक्तम् अनीप्सितमपि कारकं कर्मसप्ञं स्यात् इति नियमः। एतदपि अस्माभिः गतसप्ताहे चर्चितः विषयः। अर्थात् तत्र ग्रामं गच्छन् तृणं स्पृशति इत्यत्र किं भवति? गच्छति इति अस्ति, गमनक्रियायाः ईप्सिततम विषयः अस्ति ग्रामः। ग्रामं गच्छति इति तत्र कर्तुरीप्सिततमं कर्म इति कर्मसंज्ञा भवति। कर्मणि द्वितीया इति द्वितीया।
परन्तु तृणं स्पृशति इत्यत्र ईप्सिततमक्रिया नास्ति। तर्हि तत्र अयं नियमः तथा युक्तं च अनीप्सितम् इति तत्र नियमः। तेन नियमेन तत्र किं भवति? तेन नियमेन अनीप्सितकारकं तत्र कर्मसत्यं स्यात् इति वयं गतदिने तस्मिन् विषये अपि चर्चां कृतवन्तः। पुनः तृतीयः तत्र अपरमेकम् उदाहरणमपि अस्माभिः चर्चितं। तत् किमासीत्? एतत् देवदत्तः विषं भुङ्क्ते इति एकः प्रयोगः। देवदत्तः विषं भुङ्क्ते इति भवति। तत्र कश्चन देवदत्तं गृहीतवान्, तं मारयितुम् इच्छति। शत्रुः, वैरिः, वैरिणा निगृह्यमाणः देवदत्तः अस्ति। तर्हि मारणाय, निग्रहणाय विषं ददाति। तर्हि प्रयोगः तु विषं भुङ्क्ते इत्येव प्रयोगः भवति, परन्तु तस्य ईप्सिततमम् अस्ति वा? अहं विषं, कश्चन शत्रुः बलेन विषं खादयति, विषं भुङ्क्ते। तर्हि देवदत्तः ओदनं भुङ्क्ते इत्यस्ति। देवदत्तः ओदनं भुङ्क्ते, तत्र कथमस्ति? देवदत्तस्य ईप्सिततमम् अस्ति ओदनम्, ईप्सिततमम् अस्ति, सः स्वेच्छया ईप्सिततमं तदस्ति, तेन तद् भिन्नः तत्रापि। परन्तु प्रक्रिया समाना अस्ति। बलेन खादति, अनीप्सितखादनम्, ईप्सितखादनम्, द्वयोः मध्ये प्रक्रिया मध्ये भेदः नास्ति। वस्तु मुखे स्थापयति, तद् गलविवरद्वारा अन्तः गच्छति, सा क्रिया तु समाना अस्ति। तत्तु ईप्सिततमक्रिया वा भवतु, अनीप्सिततमक्रिया वा भवतु, तत्र प्रक्रिया तु समाना अस्ति। अर्थात् व्यापारः समानः, व्यापारः तु समानः अस्ति, परन्तु तत्र भेदः कः? ओदनं भुङ्क्ते इत्यत्र ईप्सिततमक्रिया अस्ति, विषं भुङ्क्ते इत्यत्र तदपि कीदृशसन्दर्भः? देवदत्तः यदा वैरिणा निगृह्यमाणः अनिच्छन्नपि विषं भुङ्क्ते, तदा इदम् उदाहरणं, तथा चिन्तनीयम्। अथवा कोऽपि आत्महत्यां कर्तुं विषं भुङ्क्ते, तर्हि तत्र तु ईप्सिततमम् अस्ति, तत्र अनीप्सितत्वं नास्ति। बलेन खादयति, बलेन तत्र ददाति। तर्हि गल बिल अथ संयोगरूप फलाश्रयत्वेन इष्यमाणः ओदनः एकत्र। तत्र कर्मसंज्ञा यथा भवति तथैव विषं भुङ्क्ते इत्यत्रापि इच्छायाः अभावेपि गलबिल अथ संयोगरूप फलाश्रयत्वात् विषस्य कर्मसंज्ञा। तत्र नियमः अस्ति तथा युक्तं च अनीप्सितम् इति नियमः। एषः नियमः अपि गतसप्ताहे अस्माभिः चर्चितः नियमः, अस्माभिः अयं नियमः अपि चर्चितः। ततः द्वितीया, अत्र विषस्य देशत्वे अपि इच्छां वर्जयित्वा ईप्सिततमवत् सर्वमस्ति इति कर्मसंज्ञा भवति इति तत्र कर्मसंज्ञा भवति इति एतत् केवलं पुनस्मारणाय मया उक्तः। ततः वयम् इदानीम् एतदपि किञ्चित् आरब्धम् अस्माभिः गत शनिवासरे अथवा भवतां शुक्रवासरे अमेरिका। गोपालः गां दोग्धिपयः, वामनः बलिं याचते वसुधां, पान्थः माणवकं पन्थानं पृच्छति। अनन्तरं पुनः किमस्ति? गुरुः द्बालं धर्मं ब्रूते, कृषीवलः अजां ग्रामं नयति इति तत्र कानिचन उदाहरणानि दत्तानि सन्ति। तत्र पश्यतु भवन्तः, तत्र वैशिष्ट्यं नाम तत्र सर्वेषु वाक्येषु क्रियाद्वयं कर्मद्वयम् अस्ति। उदाहरणाय गोपालः गां दोग्धिपयः इति अस्ति। गोपालः पयः दोग्धि इति, पयः इति द्वितीया एकवचनं नपुंसकलिङ्गमस्ति, द्वितीया एकवचनं कर्मसंज्ञा,
गाम् इत्यपि अत्र कर्म अस्ति द्वितीया एकवचने। बलिं याचते वसुधाम् इत्यत्रापि एवमस्ति, तत्रापि कर्मद्वयम्। याचते, किं याचते? वसुधां याचते इति तत्रापि तत्र एका कर्मसंज्ञा, अनन्तरं बलिम् इति तत्र द्वितीया एकवचनं, तत्रापि कर्मकारकमस्ति। तर्हि एवमेवम् अन्येषु उदाहरणेषु अपि माणवकं पन्थानं, गुरुः बालं धर्मं ब्रूते, बालं धर्मम्, अनन्तरं कृषीवलः अजां ग्रामं नयति इत्यत्र अजाम् इत्यपि अस्ति, ग्रामं नयति इति ग्रामम् इत्यपि कर्म अस्ति। तर्हि अत्र सर्वत्र कर्मद्वयमस्ति। तर्हि एताः क्रियाः द्विकर्मकाः क्रियाः इति उच्यन्ते। एताः क्रियाः अत्र सन्ति, दुग्धी, याचते, पृच्छति, ब्रूते, नयति इत्येताः क्रियाः द्विकर्मकाः क्रियाः इति अस्ति। तत्र वयं किञ्चित् तस्य विवरणं पश्यामः। तत्र एवमस्ति, अस्य नियमः अस्ति अकथितं च इति अत्र नियमः। अकथितम् इति अस्ति। अकथितम् इत्युक्ते न कथितम् इति अस्ति। पाणिनेः सूत्रमस्ति तत्र अकथितं च इति तत्र सूत्रमस्ति। एकक्षणम्। अत्र भवन्तः स्क्रीन् मध्ये द्रष्टुं शक्नुवन्ति। इदं सूत्रमस्ति, तत्र अकथितं च इति अत्र नियमः। क्षम्यतां भवतां मैक् कृपया म्यूट् कृत्वा वार्तां। तत्र पश्यतु, अकथितं च यत् कारकं कर्मसंज्ञं स्यात् इति अस्ति। अकथितम् इत्युक्ते न कथितं, न उक्तम्, अकथितं यत् कारकम्। अर्थात् एतस्य एक बेसिक् नियमः अस्ति। एकं वाक्यमस्ति, विवक्षातः कारकाणि भवन्ति इति एकं वाक्यं। किं वाक्यमस्ति? विवक्षातः कारकाणि भवन्ति इति एकं वाक्यमस्ति। अर्थात् कारकाणि विवक्षातः भवन्ति। तद् एक महत्त्वपूर्णं वाक्यमस्ति, विवक्षातः कारकाणि भवन्ति इति अस्ति। कारणं वक्तुः इच्छा, विवक्षा। एकक्षणम्। आम्, विवक्षातः कारकाणि भवन्ति इति एकं वाक्यम्। एतद् स्मर्तव्यमस्ति। अर्थात् एतस्य आशयः एवमस्ति, यः वक्ता भवति तस्य इच्छा, तदनुसारं कारकाणां कुत्रचित् प्रयोगः भवति। यदा सः कारकविवक्षा कर्तुं शक्नोति, कुत्रचित् कारकस्य अविवक्षा अपि भवितुम् अर्हति। तर्हि तादृश कश्चन सन्दर्भः भवति। तत्र एतासां क्रियाणां प्रयोगे तथा अस्ति, अकथितम् इति। तत्र पश्यतु, केन अकथितम् इति अस्ति, अर्थात् अनुक्तम्। अकथितम् इत्युक्ते अनुक्तम् अथवा अनिर्दिष्टम् इत्यर्थः। केन अनिर्दिष्टं? निर्देशः केनापि क्रियते खलु। यदि कथनमस्ति, कथनम् अकथितम् इति उक्तं। केन अकथितम् अथवा केन न कथितम् इति प्रश्नः। तर्हि तस्य उत्तरमस्ति, अपादानादि विशेष कथाभिः इति उक्तं तत्र। अर्थात् अपादानादि विशेष कारकैः अकथितम् इत्यर्थः। अर्थात् अपादानादि
विशेषकारकैः अकथितम् इति अस्ति। तर्हि तादृशे सन्दर्भे यत्र अकथितम् अस्ति कर्म, तत्र यत्र अपादानादि विशेषकारकाणां विवक्षा नास्ति अथवा अपादानादि कारकाणि अकथितानि भवन्ति, तादृश संदर्भे किं भवति? तत्र कर्मसंज्ञा भवति इति कश्चन नियमः। उदाहरणेन एतत् स्पष्टं भवति। तत्र किमस्ति? तत्र पश्यतु, उदाहरणम् अस्ति। तत्र एतद् वाक्यं पूर्णं कृत्वा वयम् अत्र अग्रे गच्छामः। एकक्षणम्। पश्यतु, तत्र एक वाक्यमस्ति, अकथितं च इति। अपादानादि विशेषैः अविवक्षितं कारकं कर्मसंज्ञं स्यात् इति तत्र उक्तमस्ति। अपादानादि विशेषैः अविवक्षितं कारकं कर्मसंज्ञं स्यात्। तत्र कर्मसंज्ञा विधायकं सूत्रमस्ति। एतत् तत्रापि नियमः अस्ति। एतस्य सूत्रस्य अथवा एतस्य नियमस्य प्रवृत्तिः कुत्र भवति? सर्वत्र भवति चेत् पुनः कारकव्यवस्था न भवति। यदि मम इच्छा नास्ति, विवक्षातः कारकाणि भवन्ति इति शास्त्रे अस्ति खलु, मम विवक्षा नास्ति इति कृत्वा भवन्तः कर्मकारकस्य स्थाने अपादानादिकारकम्, अपादानादिकारकस्य स्थाने कर्मकारकं वा कर्तुं न शक्यते। यदा इच्छति तथा कर्तुं न शक्यते। कुत्र इति नियमः अस्ति? अविवक्षा कुत्र भवति, भवितुमर्हति, अथवा अयं प्रयोगः, अस्य प्रवृत्तिः कुत्र भवति इति नियमः, प्रश्नः। तर्हि तस्य उत्तरमस्ति, यत्र द्विकर्मकत्वम् अस्ति, द्विकर्मकस्थले सूत्रस्य अस्य प्रवृत्तिः इति अस्ति। यत्र वाक्ये द्विकर्मकमस्ति तत्र किमस्ति? अस्य प्रवृत्तिः यत्र भवति तत्र कर्मद्वयं भवति। तस्य वयम् एवं नाम दद्मः। एकं तु प्रधानकर्म भवति, प्रधानं कर्म भवति। यदा कर्तुरीप्सिततमं कर्म, मुख्यकर्म अथवा प्रधानकर्म। द्वितीयमस्ति गौणकर्म इत्युच्यते। गौणकर्म इत्युच्यते। तदेव तत्र अस्य प्रवृत्तिः यत्र भवति तत्र कर्तुरीप्सिततमं कर्म इति सूत्रेण एव सिद्धं प्रधानकर्म। अन्यत् भवत्येव। एककर्म तु प्रधानकर्म भवत्येव। यदा गोपालः गां दोग्धिपयः, गोपालः गां दोग्धिपयः इत्यत्र पयः इति प्रधानं कर्म, पयः इति प्रधानं कर्म तद्भवत्येव। प्रधानकर्म तु भवत्येव, तत्र परिवर्तनं कर्तुं न शक्यते। तत्र कर्तुरीप्सिततमं कर्म तद्वयं जानीमः। गोपालः पयः दोग्धी इति, पयः इति द्वितीया एकवचनं, कर्मणि द्वितीया, तत्र कर्तुरीप्सिततमं कर्म इति कर्मसंज्ञा। तर्हि तेन तादृशकर्मणा युक्तम् अपादानं, संप्रदानम्, अधिकरणं वा भवति। अर्थात् यदा पयः दोग्धी, पयः दोग्धी दुहति, दोहनं करोति। कुतः, कस्मात् इति अपादान आकांक्षा भवति। अर्थात् दोहनं करोति, कुतः दोहनं करोति, कस्मात् दोहनं करोति इति अपादानमस्ति। तत्र वस्तुतः गौ, वस्तुतः अपादानमस्ति। अर्थात् ततः दोहनं करोति, तर्हि अपादानमस्ति। अथवा कुत्रचित् सम्प्रदानं भवति, कुत्रचित् अधिकरणं भवति, तद् उदाहरणेन वयं पश्यामः। परन्तु यत्र तादृशकर्मणा युक्तम् अपादानं, सम्प्रदानम्, अधिकरणं वा भवति, तत्र अपादानत्वेन तस्य विवक्षा नास्ति, वक्तुः इच्छा नास्ति। तत्र अपादानत्वेन अविवक्षित्वा कर्मत्वेन विवक्षायां
कर्मसंज्ञा भवति। तत्र अपादानविवक्षां न कृत्वा किं भवति? कर्मसंज्ञा विवक्षा भवति, कर्मकारकविवक्षा भवति, कर्मत्वविवक्षा भवति। तर्हि तादृशसन्दर्भे तस्य कर्मसंज्ञा भवति। तर्हि अनेन सूत्रेण यस्य कर्मसंज्ञा तद् गौणं कर्म इत्युच्यते। तर्हि द्विकर्मकवाक्येषु एकं मुख्यं कर्म अथवा प्रधानं कर्म, कर्तुरीप्सिततमं कर्म, द्वितीयं गौणं कर्म, तत् किमस्ति? तद् अविवक्षितकर्म इति उच्यते। अविवक्षितं कर्म अथवा अपादान, तदेव अविवक्षितकर्म अथवा गौणकर्म इति उच्यते, गौणं कर्म इति उच्यते। तर्हि द्विकर्मकवाक्येषु कर्मपदद्वयम्, एकं प्रधानं कर्म अपरं तु गौणं कर्म इति भवति। तदेव इदानीं वयम् एकैकं उदाहरणं किञ्चित् विस्तरेण पश्यामः। तत्र प्रथमम् एकं वाक्यं वयं स्वीकुर्मः। गोपालः गां दोग्धि पयः इति वाक्यं स्वीकुर्मः। गोपालः गां दोग्धि पयः। अत्र पश्यतु, दुह धातु अस्ति, दोग्धि इत्यत्र वयं जानीमः। दुह धातोः अर्थः किमस्ति? द्रव्य विभागरूपं फलं। तत्र तद्भवन्तः जानन्तु, धातोः भागद्वयं, फलं, व्यापारः च। धातोः भागद्वयं, तदस्माभिः प्रथमवर्गेषु अस्माभिः चर्चितः विषयः। फलम् अत्र किमस्ति? द्रव्य विभागरूपं फलं। व्यापारः तदनुकूलः व्यापारः इति तत्र फलमपि अस्ति दुह धातोः, व्यापारः अपि अत्र दर्शितः। द्रव्य विभागरूपं फलं, तदनुकूल व्यापारः च। विभागरूप फलाश्रयत्वात् कुतः विभागः भवति? विभागः अर्थात् दुग्धस्य विश्लेषः कुतः भवति? गौः इत्यस्मात्, रैट्? तत्र विभागात्, तेन विभागः तत्र आश्रयः भवति। कस्य विभागः भवति? पयसः विभागः भवति, पयसः। तर्हि तत्र किमस्ति? विभागरूप फलाश्रयत्वात् विभागरूपफलं पयसः कर्तुरीप्सिततमं कर्म इत्यनेन कर्मत्। तत्र विभागरूपं फलं, फलाश्रयत्वं, फलस्य आश्रयः पयः, तेन कर्तुरीप्सिततमं कर्म इत्यनेन कर्मत्वं भवति। अत एव अस्य मुख्यकर्मत्वं। पश्यतु, गां दोग्धिपयः इत्यत्र पयसः मुख्यकर्मणः लक्षणम् एतत्। अत एव अस्य मुख्यकर्मत्वम् इति अस्ति। गोस्तु अवधित्वात् अपादानत्वं। गोः करोति न, गोः पयः दोग्धि, गोः इति पंचमी एकवचनं। गोस्तु अवधित्वात् अपादानत्वम्। अत्र गौ यद्भवति तत् किं भवति? अपादानमस्ति, वस्तुतः अपादानमस्ति, परन्तु किमस्ति? तद् अपादानत्वस्य अविवक्षायां कर्मत्वम् अनेन विवक्ष्यते इति अस्ति। तद् अपादानत्वस्य अविवक्षायां कर्मत्वम् अनेन विवक्ष्यते। अत्र अपादानकारकस्य अविवक्षा अथवा अकथनम्, अकथितम् इति उक्तं खलु। तर्हि कर्मत्वम् अनेन विवक्ष्यते। अत एव गोः अप्रधानकर्मत्वं, प्रधानकर्मत्वम् अनन्तरम् अप्रधानकर्मत्वम् इति द्विधा। तर्हि अत्र अतः इदानीम् अप्रधानकर्मत्वम् अकथितं च इति सूत्रेण, कर्तुरीप्सिततमं कर्म इति सूत्रेण प्रधानकर्मत्वम्, अकथितं च इति सूत्रेण अप्रधानकर्मत्वं। परन्तु उभयत्रापि कर्मणि द्वितीया इति सूत्रेण
इति नियमानुसारं द्वितीया विभक्ति भवति। उभयत्रापि द्वितीया विभक्ति। विभक्तिविधायकसूत्रम् एकमेव अस्ति। एवमेवं कर्तुरीप्सिततमं कर्म इति सूत्रेण कर्मसंज्ञा तस्य कृते भिन्न विभक्तिविधायकं सूत्रम् अकथितं च इति कर्मसंज्ञा विधाय विधीयते तस्य भिन्न द्वितीया विभक्तिविधायकं सूत्रम् इति नास्ति। द्वितीया विभक्तिविधायकं सूत्रम् एकमेव, कर्मणि द्वितीया इति तत्र नियमः। तर्हि उभयत्रापि द्वितीया कर्मणि द्वितीया इति सूत्रेण भवति इति तत्र नियमः। इदानीम् एतस्य उदाहरणस्य पूर्णरूपेण तत्र विश्लेषणं जातमस्ति। यदि पश्यतु, यदि कर्मणः तत्र अपादानादि विवक्षा अस्ति इति चिन्तयतु। अस्मिन् वाक्ये यदि अपादान विवक्षा अस्ति तर्हि गाम् इति द्वितीया न भवति। गाम् इति द्वितीया न भवति। यदि विवक्षा अस्ति चेत् तत्र किं भवति? किं कारकं भवति? इदानीं पश्यतु, अपादानमस्ति खलु, तत् अपादानकारकमस्ति। तर्हि तत्र विवक्षा नास्ति, वक्तुः इच्छा नास्ति तत्र तदा अपादानकारकं कर्तुं। तर्हि स कर्मकारकं कर्तुम् अधिकारः। तर्हि यदि कर्मकारकं न करोति, कर्मसंज्ञा नास्ति चेत् अपादानसंज्ञा भवति, तर्हि पञ्चमी भवति। यदि अयं नियमः गोः यदि अपादानत्वेन विवक्षा तदा गोपालः गोः पयः दोग्धि इति प्रयोगः संभवति इति नियमः। तत्र भवन्तः इदानीं ज्ञातवन्तः स्युः। अर्थात् तत्र अयं नियमः भवति, यदि अपादानकारकस्य विवक्षा भवति, अपादानकारकस्य विवक्षा भवति तर्हि तत्र पञ्चमी भवति। अपादानकारकस्य विवक्षा यदि नास्ति तर्हि तत्र किं भवति? तत्र एतद् भवति किं पञ्चमी विवक्षा नास्ति चेत् एतद् कर्मसंज्ञा भवति, अकथितं च इति तत्र नियमः भवति इति एकम् उदाहरणं। तर्हि भवन्तः इदानीं वस्तुतः अस्मिन् द्विकर्मकवाक्ये 3 पॉइंट्स् अस्माभिः स्मर्तव्यमस्ति। एकमस्ति अस्मिन् वाक्ये कर्मद्वयम्, एकं प्रधानं कर्म, एकम् अप्रधानं कर्म अथवा गौणं कर्म। प्रधानं कर्म कर्तुरीप्सिततमं कर्म, अप्रधान कर्म अत्र अकथितं च इति नियमः। तर्हि अप्रधान कर्म सर्वत्र प्रयोक्तुं न शक्यते। यत्र द्विकर्मकप्रयोगः भवति तत्रैव अस्य प्रयोगः भवति। तर्हि इदानीं भवताम् एकः प्रश्नः भवति। कः प्रश्नः? द्विकर्मकक्रियाः काः भवन्ति? तत्र नियमः अस्ति वा? तत्र नियमः अस्ति। द्विकर्मकक्रियाः निर्दिष्टाः सन्ति, तद् वयम् अग्रे पश्यामः। पश्यतु, इदानीम् अपरं चर्चायाः विषयः। इदानीं भवन्तः वदन्तु, वामनः बलिं याचते वसुधाम्। अत्र मुख्यकर्म प्रधानं कर्म किं भवितुमर्हति? वसुधाम् वसुधाम् इति वसुधा मुख्यकर्म भवितुमर्हति खलु। किमस्ति तत्र? याच इति धातुः अस्ति। धातुः अस्ति याच धातुः। याच धातोः अर्थः अस्ति, प्रस्तुतः याचते इत्यस्य अर्थः कः? फलं किमस्ति? याचते इत्युक्ते अन्यस्य कस्यापि हस्ते किमपि अस्ति, तस्य स्वामित्वम् अन्यस्मै। तस्मात् तस्य स्वामित्वस्य निवृत्ति, स्वस्वामित्वस्य उत्पत्ति, तदेव वस्तुतः याचनस्य फलम्। यदा वयं विश्लेषणं कुर्मः, याचनमिति यदा बलिः वामनः बलिं वसुधां याचते, इदानीं वसुधा कस्य हस्ते अस्ति? बलि तस्य हस्ते अस्ति, तस्य स्वत्वमस्ति। तर्हि तस्य निवृत्ति अनन्तरं वामनस्य स्वत्व उत्पत्ति, अर्थात् तद् वामनस्य भवति इति याचते इत्यत्र विषयः। याज धातु, तत्र याज धातोः अर्थः परस्वत्व निवृत्तिपूर्वक स्वस्वत्व उत्पत्तिरूपं फलम्। तदनुकूलः व्यापारः च। अस्य व्यापारः अपि भवति। कश्चन व्यापारः भवति, व्यापारं विना तु क्रिया न भवति।
तर्हि अत्र पश्यतु, अत्र कस्य कस्य स्वत्व उत्पत्ति इत्यादि विषयः अस्ति? वसुधायाः विषयः अस्ति। तदेव स्वत्व उत्पत्तिरूप फलाश्रयत्वात् वसुधायाः कर्तुरीप्सिततमं कर्म इत्यनेनैव कर्मत्वम्। अत्र किमस्ति? मुख्यकर्म अस्ति। अतः वसुधायाः मुख्यकर्मत्वम्। अस्मिन् वाक्ये कर्मद्वयं, वसुधाम् अनन्तरं बलिम्। तर्हि वसुधाम् इत्यस्य मुख्यकर्मत्वं भवति, स्पष्टमेतत्। अग्रे गच्छामः। इदानीं कस्मात् याचते इति प्रश्नः। कस्मात् याचते? तत्र एवमस्ति, बलेः याचते। याचनं कस्य पुरतः क्रियते? बलेः। कारणं तत्र सः बलिः तत्र वस्तुतः अपादानमस्ति। बलिः तत्र अपादानमस्ति। बलेः तु अवधित्वात् अपादानत्वम्। तदपादानत्वस्य अविवक्षायां कर्मत्वम् अनेन सूत्रेण विधीयते, अकथितं च इति सूत्रम्। तर्हि अत्र बलि इति अपादानकारकस्य अविवक्षा, कर्मकारकस्य विवक्षा। तर्हि अकथितं च इति तत्र सूत्रेण तत्र किं भवति? तत्र कर्मसंज्ञा भवति। कर्मसंज्ञा भवति चेत् बलेः अप्रधानकर्मत्वं। यत्र अकथितं च इति कर्मसंज्ञा भवति तद् अप्रधानकर्म भवति। तर्हि अत्र अस्मिन् वाक्ये वामनः बलिं याचते वसुधाम् इत्यत्र वसुधाम् इति प्रधानकर्म अथवा मुख्यकर्म, बलिम् इति अप्रधानकर्म। ततः उभयत्रापि द्वितीया भवति, कर्मणि द्वितीया इति सूत्रेण। कर्मणि द्वितीया इति सूत्रेण तत्र किं भवति? उभयत्रापि द्वितीया विभक्ति। अपादानत्वं, यदि अपादानत्वस्यैव विवक्षा भवति इति चिन्तयतु। विवक्षा इति वक्तुः इच्छा अस्ति। यदि अहं चिन्तयामि मम कर्मकारकस्य विवक्षा नास्ति, अहं कर्मत्वेन विवक्षां न इच्छामि, अहम् अपादानं विवक्षां करोमि, तर्हि कथं वाक्यं भवेत्? तस्य उदाहरणं दत्तं, पश्यतु। वामनः बलेः वसुधां याचते। वामनः बलेः वसुधां याचते इति प्रयोगः भवति। तत्र बलेः इति भवति, तत्र बलेः इति भवति, बलिम् इति न भवति। यत्र विवक्षा अस्ति अपादानकारकस्य तत्र बलेः इति प्रयोगः भवति। यदि यत्र विवक्षा नास्ति तर्हि तत्र कीदृशप्रयोगः भवति? बलिम् इति तत्र कर्मसंज्ञा भवति, कर्मसंज्ञा भवति, अनन्तरं तत्र एतत् अर्थात् कर्मणि द्वितीया इति द्वितीया विभक्ति भवति इति अस्य नियमः। तर्हि तत्र वयम् अग्रे गच्छामः। इदानीम् अपरम् एकम् उदाहरणं पश्यामः। इदानीम् एतया दृष्ट्या भवन्तः अपि तत्र विश्लेषणं कर्तुं शक्नुवन्ति। अपरमेकम् उदाहरणमस्ति। द्वित्रि उदाहरणानि पश्यामः वयं, पञ्चषट्। अपरमस्ति किमस्ति? पान्थः माणवकं पन्थानं पृच्छति। माणवकं पन्थानं पृच्छति। अत्र पश्यतु, अत्र प्रधानकर्म किं भवति, अप्रधानकर्म किं भवति? किमस्ति? पृच्छति इत्युक्ते कः अर्थः इति प्रश्नः। पृच्छ धातु, पृच्छ धातोः कः अर्थः? पश्यतु, एतत् केवलं ज्ञानाय वदामि। सर्वेषामपि धातूनाम् एवं विश्लेषणं कर्तुं शक्यते। जिज्ञासितव्य अर्थज्ञानरूपं फलम् इति अस्ति। काचित् जिज्ञासा भवति, तस्य ज्ञानं, जिज्ञासितव्य अर्थज्ञानरूपं फलं। तदनुकूलः केन पथा गन्तव्यम् अभिलाषादिरूपव्यापारश्च। तत्र अभिलाषा इति व्यापारः पृच्छधातोः जिज्ञासितव्य
अर्थज्ञानरूपं फलं तदनुकूलः व्यापारः केन पथा गन्तव्यम् इति अभिलाषा किं पृच्छति पान्थः माणवकं पन्थानं पृच्छति कश्चन यात्रां करोति प्रवासं करोति मार्गं न स्मरति तर्हि कश्चन माणवकः बालः दृष्टः तं बालं पृच्छति गमनमार्गं पृच्छति केन मार्गेण गन्तव्यम् इति तदेव वाक्यस्य आशयः पान्थः यात्रिकः माणवकं बालकं पन्थानं मार्गं पृच्छति इति तत्र वाक्यं तर्हि मुख्यकर्म नाम पन्थानमस्ति पन्था अस्ति पश्यतु ज्ञानरूपफलाश्रयत्वात् पथः कर्तुरीप्सिततमं कर्म इत्यनेनैव तत्र कर्मसंज्ञा भवति तस्य तेन सूत्रेण कर्मसंज्ञा भवति केन सूत्रेण कर्तुरीप्सिततमं कर्म मुख्यकर्म अस्ति प्रधानं कर्म अस्ति माणवकस्य तु अवधित्वात् अपादानत्वं माणवकः अत्र वस्तुतः अवधि अस्ति तेन अपादानत्वं तदपादानत्वस्य अविवक्षायां तत्र किं भवति कर्मत्वम् अपादानस्य अविवक्षायां कर्मत्वं कर्तुरि आकथितं च इति इदानीं पश्यतु अतः माणवकस्य अप्रधानकर्मत्वं तर्हि उभयत्रापि द्वितीया तर्हि माणवकः अप्रधानकर्म पन्थाः प्रधानकर्म इति भवति तत्र एतस्मिन् वाक्ये अपादानत्वमेव यदि विवक्षिता भवति यदि यदि अपादानकारकस्य विवक्षा अस्ति तर्हि किं भवति माणवकात् पन्थानं पृच्छति इति प्रयोगः भवति पान्थः माणवकात् पन्थानं पृच्छति इति भवति परन्तु विवक्षा अस्ति चेत् अपादानकारकस्य विवक्षा अस्ति चेत् यदि अपादानकारकस्य विवक्षा नास्ति तर्हि कर्मसंज्ञा भवति कर्मविवक्षा भवति माणवकं पन्थानं पृच्छति उभयत्रापि द्वितीय इति एतत् उदाहरणं पृच्छति इति उदाहरणं गुरुः बालं धर्मं ब्रूते इति अस्ति पश्यतु इदानीं स्पष्टमस्ति तत्र किमस्ति गुरुः बालं धर्मं ब्रूते अर्थात् अत्र किमस्ति किं ब्रूते तन् मुख्यकर्म भवति धर्मं ब्रूते धर्मम् इति मुख्यं भवति धर्मं ब्रूते कस्मै कस्मै ब्रूते बालकम् इति अत्र अस्ति यदि यदि वस्तुतः बालकाय इति सम्प्रदानं गुरुः बालकाय धर्मं ब्रूते इति बालः वस्तुतः अस्मिन् वाक्ये किमस्ति कर्मकारकमस्ति क्षम्यतां सम्प्रदानकारकम् अस्ति सम्प्रदानकारकम् अस्ति ब्रूधातोः किमर्थं कः अर्थः ज्ञानरूपं फलं तदनुकूलः शब्दप्रयोगरूपः व्यापारः इति अस्ति पश्यतु ज्ञानरूपफलाश्रयत्वात् धर्मस्य कर्तुरीप्सितमं कर्म इति कर्मसंज्ञा भवति तत्र धर्मं कर्म प्रधानकर्म बालस्य तु कर्मभूतधर्मेण अभिप्रेति सम्प्रदानत्वं तद् वयं पठितवन्तः न कर्मणा यम् अभिप्रेति तत् सम्प्रदानम् इति वयं पठितवन्तः पूर्वतनवर्गे कर्मणा यम् अभिप्रेति स सम्प्रदानम् इति अस्ति नियमः तर्हि अत्र अभिप्रेयमाणत्वात् सम्प्रदानत्वं तर्हि सम्प्रदानत्वस्य अविवक्षायां बालस्य अनेन कर्मत्वम् अत्र बालः वस्तुतः सम्प्रदानं परन्तु सम्प्रदानस्य अविवक्षया अत्र कर्मत्वं तर्हि अप्रधानकर्म कर्मणि द्वितीया इति बालस्य सम्प्रदानत्वेन विवक्षा भवति चेत् कथं वाक्यं भवति पश्यतु यदि सम्प्रदानविवक्षा अस्ति चेत् गुरुः बालाय धर्मं ब्रूते इति प्रयोगः भवति इतोपि एकम् उदाहरणं कृषीवलः अजां नयति इति एकं वाक्यं मुख्यकर्म किमस्ति
ग्रामं नयति अजां नयति अजाम अजाम अजाम् इति भवति अजां नयति ग्रामः न भवति अजां नयति ग्रामः अधिकरणमस्ति खलु ग्रामः अधिकरणमस्ति ग्रामं प्रति नयति ग्रामः अधिकरणमस्ति मुख्यकर्म अजाम् इति अस्ति धातोः अर्थः किमस्ति प्राप्तिरूपं फलं तदनुकूल योग्य मार्ग संयोजनादिरूप व्यापारः इति तत्र नियमः तत्र तस्य व्याख्या प्राप्तिरूप फलाश्रयत्वाद् अजायाः तत्र प्राप्ति कस्य भवति अजस्य भवति खलु अजायाः भवति खलु तर्हि तत्र अजायाः कर्तुरीप्सिततमम् इत्यनेनैव कर्मत्वं भवति तत्र अजायाः आधारः कर्म ग्रामः तेन अधिकरणं भवति ग्रामस्य अधिकरणत्व अविवक्षायाम् अनेन कर्म पश्यतु ग्रामस्य अधिकरणकारकत्वम् अस्ति परन्तु तस्य अविवक्षा ततः उभयत्रापि द्वितीया कर्मणि द्वितीया इति सूत्रेण भवति यदि ग्रामस्य अधिकरणत्वं विवक्ष्यते तदा पश्यतु कथं वाक्यं भवति कृषीवलः ग्रामे अजां नयति इति भवति अजां नयति अधिकरणकारकं भवति अजां ग्रामे अजां नयति इति प्रयोगः सम्भवति परन्तु अत्र विवक्षा नास्ति इदानीं वयं पश्यामः इदानीं मम प्रथमः प्रश्नः आसीत् तर्हि वयं किं किम् उक्तवन्तः एतानि वाक्यानि द्विकर्मक वाक्यानि अत्र याः क्रियाः भवन्ति ताः द्विकर्मकक्रियाः यत्र द्विकर्मकक्रिया भवति तत्र प्रधानं कर्म भवति अप्रधानं कर्म भवति तर्हि इदानीं प्रश्नः के द्विकर्मकधातवः इति प्रश्नः के द्विकर्मकधातवः इति प्रश्नः तर्हि तस्य उत्तरं तत्र एवमस्ति दोग्धि याचते पचति दण्डयति रुणद्धि पृच्छति चिनोति ब्रूते शास्ति जयति मध्नाति अनन्तरं मध्नाति तत्र मुद्रणदोषः जातः अस्ति मध्नाति इति मथ मुष्णाति अनन्तरं नयति नयति अत्र एकक्षणम् मध्नाति इति अस्ति तर्हि तत्र एवमस्ति एकक्षणं मुद्रणं करिष्यामि मध्नाति एषः धकारः भवति खलु तत्र अन्यथा अर्थः भिन्नः भवति मध्नाति एवं भवति मध्नाति इति भवति मुष्णाति नयति हरति अनन्तरम् एते सर्वे धातवः तत्र भवन्ति पुनः किमस्ति मध्नाति मुष्णाति नयति हरति कर्षति वहति एतदर्थकः अपि अनन्तरं किमस्ति अत्र कश्चन अपरः नियमः अपि अस्ति केवलम् एते धातवः द्विकर्मकधातवः इति न अत्र नियमः अस्ति एतदर्थकधातवः अपि द्विकर्मकाः एव अर्थात् केवलं दोग्धि दुह धातु एव द्विकर्मक इति नास्ति अथवा याचते इति एव धातु द्विकर्मक इति नास्ति याच धातोः अर्थः यस्य यस्य धातोः अस्ति तत्सर्वं
अकर्मकधातवः। यथा उदाहरणं भिक्षते, भिक्षते, भिक्षते याचते समानार्थः, याचते भिक्षते इति समानार्थः। तेन कारणेन याच धातु अपि द्विकर्मक धातु अस्ति, भिक्ष धातु अपि द्विकर्मक धातु अस्ति। किमर्थं? तत्र तत्र समानार्थः भवति इति। तदेव उक्तम्, एतदर्थकधातवः अपि द्विकर्मकाः एव। अन्यथा वयं चिन्तयामः न न केवलं दुः धातु एव द्विकर्मक अस्ति, भिक्ष धातु द्विकर्मक नास्ति इति। तथा नास्ति, भिक्ष धातु अपि द्विकर्मक धातु अस्ति। यथा भिक्षते, भाषते, यदा पश्यतु भाषते इति प्रयोगः, भाषते इति कुत्र आगच्छति? तत्र पृच्छति इति अस्ति, पृच्छति, भाषते, तत्सर्वं समानमस्ति, वक्ति इत्यादयः। एते धातवः तत्र एकं सिद्धान्तकौमुद्याम् एककारिकारूपेण तत्र दत्ता अस्ति, संगृहीतम् अस्ति। एते धातवः अस्यां कारिकायां तत्र संगृहीताः। तत्र पश्यतु कारिका, दुह्याच् पच् दण्ड रुधि प्रचि छि ब्रू शा जि शा जि मथमुषाम्, मथमुषाम् इति अस्ति। तत्र शास् इति अस्ति, तत्र एक वर्णः गतः। दुह्याच् पच् दण्ड रुधि प्रचि छि ब्रू शास् जि मथमुषाम् इति अस्ति। कर्मयुक् स्यात् अकथितं, तथा स्या नि ह्र कृष्वहाम् इति। तत्रापि नि अस्ति, ह्र अस्ति, कृ अस्ति, कृष अस्ति, अनन्तरं वः अस्ति। तर्हि आहत्य के धातवः? दुह, याच, पच, दण्ड, रुधि, प्रच्छि, छि, भ्रू, शास, जि, मथ, मुष। नि, ह्र, कृ, कृष, वः। एते धातवः तत्र किं भवन्ति? एते धातवः द्विकर्मक धातवः इति। एते धातवः दुह, याच, पच, दण्ड, रुधि, प्रच्छि, छि, ब्रू, शास, जि, मथ, मुष इति 12 धातूनाम् एकः गणः। नि, ह्र, कृष, वः इति 4 धातूनाम् अपरः एकः गणः इति आहत्य 16 धातवः सन्ति। अनन्तरं तेषु अर्थेषु वर्तमानाः अन्ये धातवः। केवलं 16 धातूनाम् इति नास्ति, तेषाम् अर्थेषु अन्ये धातवः सन्ति चेत् तेषाम्। अत्र कश्चन भेदः अत्र एवमस्ति। इदानीम् एकचिन्तनार्थम् एकं विषयम् उपस्थापयामि, तस्मिन् विषये उत्तरं तु अहं किञ्चित् अद्य तद् पुनः समयानुसारम् अहं सूचयामि। यदा भवन्तः कर्तरि प्रयोगः भवति, अनन्तरं कर्मणि प्रयोगः भवति। कर्तरि प्रयोगः कर्मणि प्रयोगः भवति चेत् तत्र कश्चन लघु प्रश्नः, यदा उदाहरणाय गोपालः गां दोग्धि पयः इति अस्ति, तर्हि कर्तरि प्रयोग कर्मणि प्रयोगे कस्य क्रियाया कस्य कर्मणः तत्र भवतां क्रियाद्वारा किं कर्म उच्यते? यदा वयं वदामः खलु कर्मणि प्रयोगः, कर्तृद्वारा यदि कर्म अभिहितमस्ति चेत् प्रथम, कर्म अभिहितं नास्ति चेत् द्वितीया। वयं पठितवन्तः पूर्वम्। अत्र दोग्धि इति क्रियापदम् अस्ति, तत्र कर्मणि प्रयोगं कृति वयं कुर्मः, दोग्धि इत्यस्य स्थाने दुह्यते इति वयं कुर्मः। तर्हि द्वयोः कर्मणोः तत्र किं न भवति? अभिहितत्वं क्रियया न भवति, एकस्य कर्मणः भवति। तर्हि तत् कस्य भवति? मुख्यकर्म प्रथमा विभक्तौ भवति वा, गौणकर्म प्रथमा विभक्तौ भवति वा इति प्रश्नः। यदा वयं कर्म तु प्रथमा विभक्तौ भवति। बालः पाठं पठति, बालेन पाठः पठ्यते। तर्हि पाठम् इति द्वितीया आसीत् कर्तरि प्रयोगे, तद् कर्मणि प्रयोगे किं जातं? तत्र प्रथमा विभक्ति भवति।
तर्हि अत्र द्वयोः अपि कर्मणोः द्वितीया विभक्ति भवति वा, द्वयोः कर्मणोः प्रथमा विभक्ति वा, एकस्य कर्मणः भवति चेत् प्रधानकर्मणः भवति वा अप्रधानकर्मणः भवति वा इति एकः चिन्तनविषयः भवतां पुरतः अस्ति। तर्हि एतस्मिन् विषये चर्चां कुर्मः वयम् अग्रे। तत्र एतद् अग्रे गत्वा तर्हि तस्मिन् सन्दर्भे भवन्तः चिन्तयन्तु, अत्र आचार्येण ग्रूप् धातूनां ग्रूप् विभागद्वयं गणद्वयं दत्तमस्ति, तस्य कश्चन विशेषः अर्थः अस्ति। तदस्ति दुह्याच् पच् दण्ड इति 12 धातूनां कश्चन एकः गणः, अनन्तरं नीहृ कृष्वहाम् इत्यत्र अपरः कश्चन चतुर्णां धातूनाम् एकः गणः। तत्र दुह्यते इत्यारभ्य मुष्यते इति पर्यन्तं कश्चन गणः, अपरः कश्चन अन्यः गणः इति अस्ति। तस्मिन् विषये वयं तत्र चर्चां कुर्मः, तस्मिन् विषये अग्रे चर्चां कुर्मः, तस्य विवरणमपि करिष्यामि। इदानीं वयं किञ्चित् अग्रे गच्छामः। महोदय, एकः प्रश्नः। बोधयति ब्रूते समानार्थः वा? किमिति? बोधयति, अहं श्रुतवती शिक्षकः छात्रं पाठं बोधयति इति। तत्र बोधयति अस्ति किल, तत्र ब्रूते इति अर्थः वा? बोधयति इत्यस्य कः अर्थः वा इति प्रश्नः? आम्, सत्यं। तस्य समानं अत्र 16 पदानि सन्ति किल। बोधयति कथं, केन सह, बोधयति इति पदस्य समानरूपं किम् अस्ति? समानपदं ब्रूते इति भवितुम् अर्हति। शास्ति, शास्ति, शासत् इति अर्थे प्रयुज्यते। ब्रूते, शास्ति इत्यादिषु अर्थेषु भवति। तस्मात् द्विकर्मकप्रयोगः भवति। तत्र शिक्षकः छात्रं तत्र एतत्, परन्तु तत्र पश्यतु, तस्य कृते अपरः कश्चन नियमः अपि अस्ति। बोधयति इत्यत्र कश्चन अपरः विषयः अपि अस्ति, तद् इदानीम् अग्रे आयाति तं विषयं, तदहं वदामि। यदा गतिबुद्धिप्रत्यवसानार्थ, कारणं तत्र बोधयति इति प्रेरणा अस्ति। बोधयति इति अस्ति खलु, निजन्तशब्दः, सः निजन्तक्रिया अस्ति। कश्चन नियमः भिन्नः अस्ति, अहं तद् वदामि भवति। तद् यदा चर्चा भवति तत्र अग्रिम यदा क्रियापदानां कर्मणां कर्मसंज्ञाविधायकानां सूत्राणां चर्चा अग्रे नयति। तर्हि इदानीं कर्तुरीप्सिततमं कर्म, अनन्तरं किम् अभवत् इदानीं तथायुक्तं च अनीप्सितं, तदनन्तरम् इदानीम् अकथितं च इति नियमत्रयम् अस्माभिः इदानीं दृष्टम्। तत्र एवमस्ति, कश्चन नियमः, एकं वाक्यं पश्यामः। तत्र पश्यतु, एकं वाक्यमस्ति तत्र, छात्रः सप्ताहं वसति, सः गोदोहं तिष्ठति इति वाक्यद्वयम्। तत्र एवमस्ति, छात्रः सप्ताहं वसति, सः गोदोहं तिष्ठति इति वाक्यद्वयम्। तत्र सप्ताहम् इति कर्म, गोदोहम् इति कर्म। पूर्वोक्त कस्मिन्नपि गणे अयं विषयः न भवति। न ईप्सिततमं, न अनीप्सित, तत्र तथायुक्तं च अनीप्सितं, न अकथितम् इति अस्ति। तत्र छात्रः सप्ताहं वसति इत्यत्र सप्ताहम् इति कर्म अस्ति, द्वितीया विभक्ति। गोदोहं तिष्ठति इत्युक्ते सप्ताहं पर्यावत् एक वीक् सप्ताहपर्यन्तं कश्चन निवासं करोति इत्यर्थः। अपरस्य अर्थः गोदोहं तिष्ठति इत्युक्ते कश्चन गोदोहकालपर्यन्तं, यदा वार्तालापं कृत्वा ग्रामीणं वाक्यं, कश्चन गोदोहनं करोति, तर्हि तस्य मित्रम् आगतवान् इति चिन्तयतु। तर्हि कियत्पर्यन्तं सः स्थितवान्?
सः कदा पर्यन्तं तिष्ठति? एतस्य गोदोहनं समाप्तं भवति तावत् कालपर्यन्तं स्थितवान् इति एकं तत्र किं भवति? तत्र भावं कालं दर्शयति, कालं दर्शयति। तत्र सप्ताहं वसति तत्र एवमपि अस्ति। तर्हि तत्र एतादृशसन्दर्भे तत्र अयम् अत्र एक वैशिष्ट्यं नाम क्रियापदानां वैशिष्ट्यं नाम अत्र वसु धातु अस्ति, स्था धातु अस्ति। धातु वसु धातु। अपरः धातुः किमस्ति? अपरः धातुः तत्र अस्ति किं? स्था धातु। उभयत्रापि तत्र वैशिष्ट्यं नाम वसु धातुः अनन्तरं स्था धातुः। तत्र धातुद्वयमपि अकर्मक धातु। यदि धातुरेव अकर्मकः भवति तर्हि कथं कर्म भवति? तत्र कर्मसंज्ञा भवति। धातुः अकर्मकः, वसु धातु अकर्मकः, स्था धातु अकर्मकः, तर्हि कर्म कथं भवति? धातुरेव अकर्मक धातु अस्ति, परन्तु प्रयोगः अस्ति। छात्रः सप्ताहं वसति, मासं वसति, वर्षं वसति। सः छात्रावासे वर्षं वसति, सः गोदोहं तिष्ठति। तर्हि अत्र नियमः अस्ति, अकर्मकधातुभिर्योगे देशः, कालः, गन्तव्यो अध्वा च कर्मसंज्ञकः इति वाच्यम् इति अस्ति। तत्र अकर्मकधातुभिः सह योगः भवति देशस्य, कालस्य, अनन्तरं भावः, अनन्तरं गन्तव्यः अध्वा। कियत् दूरं गन्तव्यं, क्रोशं, पुरातन मैल्, किलोमीटर् इत्यादि वयं वदामः खलु, तादृशशब्दानां योगः। गन्तव्यो अध्वा अर्थात् इदानीं क्रमणार्थं कियान् मार्गः अस्ति तत् गन्तव्यो अध्वा। एतेषां कर्मसंज्ञकः इति वाच्यम् इति वार्तिकमस्ति। तत्र किमस्ति? तत्र अकर्मकधातुभिः योगे कुरुपाञ्चालादिदेशवाचकः, माससंवत्सरादिकालवाचकः, भाववाचकः, क्रियावाचकः। भाव इत्युक्ते क्रिया, क्रियावाचकः। तदनन्तरं पुनः क्रोशादिमार्गपरिमाणवाचकः कर्मसंज्ञां प्राप्नोति इति अस्ति। तस्य एकैकस्य वस्तुतः एकैकम् उदाहरणम् अस्माभिः पठनीयमस्ति। पश्यामः वयं तद् इदानीं तत्र एकैक उदाहरणाय विश्लेषणार्थम् इदानीं समयः नास्ति। तेन कारणेन वयम् एतस्य विश्लेषणम्, एतस्य वार्तिकस्य उदाहरणैः सह विश्लेषणं वयं पश्यामि, अग्रिमे वर्गे पश्यामः। तत्र प्रथममस्ति छात्रः सप्ताहं वसति इति कालवाचकस्य उदाहरणं। तद् केवलम् एतस्मिन् स्लैड् मध्ये अस्ति इति कृत्वा तद् एकवारं दृष्ट्वा समापयामः। तत्र एवमस्ति, पश्यतु। वसुधातुः अत्र अकर्मकः, तथापि तद्योगे सप्ताहस्य कर्मत्वं। ततः द्वितीया कर्मणि द्वितीया इति सूत्रेण सप्ताहशब्दः कालवाचकः। तत्र सप्ताहशब्दः कालवाचकः भवति। तत्र किमस्ति? तत्र सप्ताहः वीक् इति अस्ति, हफ्ता। तर्हि सप्ताहशब्दः कालवाचकः। तत्र कालवाचकेन सह कालवाचकयोगेन तत्र तस्य कालवाचकस्य सप्ताहस्य अकर्मकधातुः अस्ति वसुधातु। तर्हि वसुधातु अकर्मकधातु, तेन सह कालवाचकस्य योगः सम्बन्धः, तस्य कर्मसंज्ञा कर्मणि द्वितीया इति द्वितीया विभक्ति। अन्य उदाहरणानि अस्माभिः तत्र विस्तरेण वयम् अनन्तरम् अग्रिमसप्ताहे पश्यामः। येषु विषयेषु इदानीं चर्चितविषये भवतां कोऽपि संशयः अस्ति तर्हि भवन्तः प्रष्टुं शक्नुवन्ति। एकनिमिषद्वयं यदि यस्य कस्यापि प्रश्नः अस्ति तर्हि अहं भवतां यदा मम ज्ञानानुसारम् उत्तरं ददामि। नमो नमः। सप्ताहं तिष्ठति, अत्र सप्ताहम् अव्ययं खलु भवति वा? न, अव्ययः नास्ति।
सप्ताह शब्दः अव्ययं नास्ति। सप्ताह शब्दः अव्ययमस्ति चेत् सप्ताहम् इति तत्र सप्ताहः इति प्रयोगः अस्ति। तत्र सर्वसु विभक्तिषु तर्हि क्रियाविशेषणं समस्तपदमस्ति न? एवं न अव्ययम्। क्रियाविशेषणं सप्ताहं पर्यन्तं तिष्ठति। क्रियाविशेषणं नास्ति। क्रियाविशेषणमिति कृदन्तशब्दाः भवन्ति। अयं शब्दः कृदन्तशब्दः नास्ति। अयं शब्दः सामासिकः शब्दः, समस्तपदम्। धन्यवादः। अन्यः कोऽपि प्रश्नः अस्ति? अस्तु, तर्हि अहं पश्यामि भवताम् इदानीम् अस्मिन् विषये यदि भवतां कोऽपि संशयः अस्ति भवन्तः मां वैयक्तिक तत्र अस्माकं गणेपि प्रष्टुं शक्नुवन्ति। तेन सह वयम् इदानीम् अद्यतनवर्गम् अत्र समापयामः। अग्रिमः वर्गः अस्माकं कारकस्य अग्रिमे शनिवासरे प्रातःकाले 10:30 भवताम् अमेरिका जनानाम् अथवा तद् भवतां तत्रत्य शुक्रवासररात्रे वयम् इदानीम् अत्र शान्तिमन्त्रम्। अहं वदामि वा? अस्तु। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरि ओम श्री गुरुभ्यो नमः।